ब्रह्म पुराणम द्वितीयो अध्याय तत्रादो स्वायंभुव मणु वंश वर्णनम लोमहर्षण उवाच सस्रष्ट्वा तो प्रजास्त्वेवम् आपवो वै प्रजापतिः लेभे वै पुरोषपत्नीं शतरूपामयोनिजाम् आपवस्य महिम्नातो दिवमावृत्य तिष्ठतः धर्मेणैव मुनिश्रेष्ठाः शतरूपा व्यजायत सा तु वर्षायुतं तप्त्वा तपःपरमदुश्चरम् भर्तारं दीप्ततपसं पुरुषं प्रत्यपद्यत स वै स्वायंभुवो विप्राः पुरुषो मनोरुच्यते तस्यैक सप्ततियुगं मन्वन्तरमिहोच्यते वैराजात् पुरुषाद्वीरं शतरूपाव्यजायत प्रियव्रतोत्तानपादो वीरात् काम्याव्यजायत काम्या नाम सुता श्रेष्ठा कर्दमस्य प्रजापतेः काम्या पुत्रास्तु चत्वारः सम्राट् कुक्षिर्विराट् प्रभुः उत्तानपादं जग्राह पुत्रमत्रि प्रजापतिः उत्तानपादाच्चतुरः सुनृता सुषुवेसुतान् धर्मस्य कन्या सुश्रोणी सुनृता नाम विश्रुता उत्पन्ना वाजी मेधेन ध्रुवस्य जननी शुभा ध्रुवं च कीर्तिमन्तं च आयुष्मन्तं वसुं तथा उत्तानपादो जनयत् सुनृतायां प्रजापतिः ध्रुवो वर्षसहस्राणि त्रीणि दिव्याणि भोद्विजाः तपस्तेपे महाभागः प्रार्थयन् सुमहद्यशः तस्मै ब्रह्मा ददो प्रीतः स्थानमात्मसमं प्रभुः अचलं चैव पुरतः सप्तर्षीणां प्रजापतिः तस्याभिमानमृद्धिं च महिमानं निरीक्ष्य च देवासुराणामाचार्यः श्लोकं प्रागुषणाजगौ अहोस्य तपसो वीर्यम् अहो श्रुतमहोद्भुतम् यमद्य पुरत कृत्वा ध्रुवं सप्तर्षय स्थिताः तस्माच्छ्लिष्टं च भव्यं च ध्रुवाचम्भुर्व्यजायत तस्माच्छ्लिष्टिं च भव्यं च ध्रुवाचम्भुर्व्यजायत श्लिष्टेराधत्त सुच्चाया पंच पुत्राण कल्मषान् रिपुं रिपुं जयं वीरं भृकलं भृकतेजसं रिपोराधत्त बृहति चक्षुषं सर्वतेजसं आजीजनत् पुष्करिण्यां वैरिण्यां चक्षुषं मणुं प्रजापतेरात्मजायां वीरन्यस्य महात्मनः मनोरजायन्त दश नट्वलायां महोजसः कन्याया मुनीशार्दूला वैराजस्य प्रजापतेः कुत्सपुरोषतद्युम्नस्त
तपस्वी सत्य वक्कविः अग्निष्टो धतिरत्रश्च सुद्युम्नश्चेति तेनव अभिमन्युश्च दशमो नट्वलायामहोजसः पुरोरजन यत्पुत्रान् षडाग्ने महाप्रभान् अंगं सुमन संस्वातिं क्रतुमंगिर सम्मयम् अंगात्सुनीतापत्यं वे वैणमेकं व्यजायत अपचारेण वेणस्य प्रकोप सुमहानभूत् प्रजार्थ मृषयोद्यस्य ममन्तुर्दक्षिणं करम् वेणस्य मथिते पाणौ सम्बभूव महान्नृपः तं दृष्ट्वा मुनय प्राहुर् एष वै मुदिता प्रजाः करिष्यति महातेजा यशश्च प्राप्स्यते महत् सद्धन्वी कवचि जातो ज्वलज्ज्वलन सन्निभः पृतुर्वैन्यस्तथा चे मां ररक्ष क्षत्र पूर्वजः राजसूयाभिषिक्तानाम् आद्यस्य वसुधापतिः तस्माच्चैव समुत्पन्नौ निपुणौ सूतमागधौ तेनेयम् गौर्मुनिश्रेष्ठा दुग्धा सस्याणि भूभृता प्रजानां वृत्तिकामेने देवैः सर्षिगणैः सह प्रजानां वृत्तिकामेण देवैः सर्षिगणैः सह पितृभिर्धनवैश्चैव गन्धर्वैरप्सरोगणैः सर्पैः पुण्यजनैश्चैव विरुद्धिः पर्वतैस्तथा तेषु तेषु च पात्रेषु दह्यमाणा वसुन्धरा प्राधात्यतेप्सितं क्षीरं तेन प्राणान् धारयन् पृथोस्तु पुत्रो धर्मज्ञो यज्ञान्तेऽन्तर्धिपातिनो शिखण्डिने हविर्धानमन्तर्धानात् यजायत हविर्धानात् षडाग्नेये दिशनाजन यत्सुतान् प्राचीन बर्हिषं शुक्रम् गयं कृष्णं व्रजाजिनो प्राचीन बर्हिर्भगवान् महानासीत् प्रजापतिः अविर्धानान् मुनिश्रेष्ठा येन संवर्धिता प्रजाः प्राचीन बर्हिर्भगवान् पृथिवीतलचारिणी समुद्रतनयायां तु कृतदारो भवत्प्रभुः महतस्तपसपारे सवर्णायां प्रजापतिः सवर्णा दत्त समुद्री दश प्राचीन बर्हिषः सर्वान् प्रचेतसो नाम धनुर्वेदस्य पारगान् अपृथग्धर्मचरणास्तेप्तप्यन्तमहत्तपः दशवर्षसहस्राणि समुद्रसलीलेशयाः तपश्चरसु पृथिवीं प्रचेतसु महीरुहाः तपश्चरत्सु पृथिवीं प्रचेतसु महीरुहाः अरक्षमाणामावर्भूर्बभूवात् प्रजाक्षयः
अरक्षमाणामावव्रोर्भभुवात्त प्रजक्षयः नाशकन् मारुतो वातुम् वृतं कमभवद्रुमैः दश वर्षसहस्राणि नश्ये कुश्चेष्टितुं प्रजाः तदुपश्रुत्य तपसा युक्ता सर्वे प्रचेतसः मुखेभ्यो वायुमग्निं च सस्रुजुर्जातमन्यवः उन्मूलानथ वृक्षांस्तु कृत्वा वायुरशोषयत् तानग्निरदहद्धोर एवमासीद्रुमक्षयः द्रुमक्षयमतो बुद्ध्वा किञ्चिच्चिष्टेषु शाकिषु उपगम्याब्रवीदेतांस्तदा सोमप्रजापतीन् कोपं यच्छत राजानः सर्वे प्राचीनबर्हिषः वृक्षशून्या कृता पृथ्वी शाम्येतामग्निमारुतो रत्नभूता च कन्येयं वृक्षाणां वरवर्णिनी भविष्यं जानता जात धृता गर्भेण वैमया मारिषा नाम नाम्नैषा वृक्षाणामिति निर्मिता भार्यावोस्तु महाभागाः सोमवंश विवर्धिनी युष्माकं तेजसोर्धेन मम चार्धेन तेजसः अस्यामुत्पत्यते विद्वान् दक्षो नाम प्रजापतिः स इमां दग्धभूयिष्ठां युष्मत्तेजो मयेन वै अग्निनाग्निः समो भूयः प्रजा संवर्धयिष्यति ततः सोमस्य वचनाज्जगृहुस्ते प्रचेतसः संहृत्य कोपं वृक्षेभ्यः पत्नीं धर्मेण मारिषाम् दशभ्यस्तु प्रचेतोभ्यो मारिषायां प्रजापतिः दक्षो यज्ञे महातेजाः सोमस्यांशेन भोद्विजाः अचरांश्च चरांश्चैव द्विपदोत्त चतुष्पदः सस्रष्ट्वा मनसा दक्षः पश्चात् असृजत स्त्रियः ददौ दश स धर्माय कश्यपाय त्रयोदश शिष्टा सोमाय राज्ञे च नक्षत्राख्य ददौ प्रभुः तासुदेवा खगगावो नागादिति जदानवाः गन्धर्वाप्सरसश्चैव जज्ञिरन्याश्च जातयः ततः प्रभृति विप्रेन्द्राः प्रजामैथुन सम्भवाः संकल्पात् दर्शनात् स्पर्शात् पूर्वेषां प्रोच्यते प्रजा मुनय ऊचुः देवानां दानवानां च गन्धर्वो रघरक्षसां सम्भवस्तु श्रुतोऽस्माभिर्दक्षस्य च महात्मनः अङ्गुष्टाद् ब्रह्मणो यज्ञे दक्ष किल शुभव्रतः वामाङ्गुष्टात् तथा चैवं तस्य पत्नी व्यजायत कथं प्राचेत सत्वं स पुनर्लेभे महातपाः एतं न संशयं सूत व्याख्यातुं त्वमीहार्हसि दौहित्रश्चैव सोमस्य कथं श्वशुरतां गतः लोमहर्षण उवाच उत्पत्तिश्च निरोधश्च नित्यं भूतेषु भोद्विजाः
ऋषयोत्र न मुह्यन्ते विद्यावन्तश्च ये जनाः युगे युगे भवन्त्येते पुनर्दक्षाधयो नृपाः पुनश्चैव निरुद्यन्ते विद्वांस्तत्र न मुह्यति ज्येष्ठ्यं कानिष्ठमप्येषां पूर्वं नासीत् द्विजोत्तमाः तप एव गरीयोऽभूत् प्रभावाश्चैव कारणम् तप एव गरीयोऽभूत् प्रभावश्चैव कारणम् इमां विसृष्टिं दक्षस्य यो विद्या सचराचराम् प्रजावानायुरुत्तीर्णः स्वर्गलोके महीयते इति श्री ब्राह्मे महापुराणे द्वितीयोऽध्यायः।